श्रीदुर्गायै नमः अधचतुर्थोऽध्यायः मध्यमचरितर्मु इन्द्रादिदेवतलो दुर्गामातनु स्तुतिं चुटा ध्यानं ॐ कालाब्राभां कटाक्षैर् अरिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तिं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्याये दुर्गां जयाख्यां त्रिदश सेवितां सिद्धिकामैः ॐ ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि बले च देव्या तां तुष्टुवोः प्रणतिनम्रसिरोधरां सा वाग्भिः प्रहर्षपुलकोद्गमचारुदेकाः देव्यायया यया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या न तास्मविदधातु सुभानिशानहा यस्याः प्रभावमतुलं भगवाननन्तो ब्रह्मा हरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभयस्य मतिं करोतु या श्रीः स्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वं किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुर क्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुर देवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैः न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदं स भूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्या समस्त सुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहासि वै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षाद्धिभिर्मुनिभिरस्त समस्तदोषैर्विद्यासि सा भगवती परमाहि देवी शब्दात्मिका सुविमलर्यजुषां निधानमुद्गीतरम्य पदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमातिहन्त्री मेधासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागर भवसागर श्रीःकैटभारिहृदयैक गौरीत्वमेव शिशिमौलिकृतप्रतिष्ठा ईषत्सहासमलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि भ्रुकुटीकरालमुद्यच्छसाङ्कसदृशच्छवियन्न सद्यः प्राणान्मुमोच महिषस्तदतीव चित्रं कै जीव्यते हि कुपितान्तकदर्शनेन देवि परमा भवति भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतन्नितं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निभृतात्मज भृत्यधारा येषां सदाभ्युदयदा भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्माण्य त्यादृतः प्रतिदिनं सुकृतीकरोति स्वर्गं प्रयाति च ततो भवति प्रसादाल्लोकत्रयेऽपि फलदा ननु देवि दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता येभिर्हतैजगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नून महितान् विनिहंसि देवि दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरा नरिषु यत् प्रहिणोषि शस्त्रं लोकान् तु रिपवोऽपि हि शस्त्रपूता इद्धं मतिर्भवति तेष्वपि तेति साध्वी खड्गप्रभानिकर विस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागता विलयमं सुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देविशीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च तु हृत देव पराक्रमाणां वैरिष्वपि प्रकटितैव दया केनोपमा भवतु तेऽस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तमस्माकमुन्मदसुरारिभवं नमस्ते न पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापद्यानिस्वनेन च चा। प्राच्यां रक्षप्रतीच्यां च च चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरि सौम्यानि यानि रूपाणि त्रैलोके विचरन्ति ते यानि चात्यर्धघोराणि तैरक्षास्मांस्तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या नमस्तैस्त्रिदशैर्दिव्यै धूपैस्तु धूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच द्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितं देवावोचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरोदे यस्त्वयास्माकं महेश्वरि संस्मृता संस्मृता त्वं नो हिंसेथाः परमापदः यश्च मध्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने तस्य पित्त विभवैर्धनदारादिसम्पदा वृद्धये स्मत्प्रसन्ना त्वं भवेथाः सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्धे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवां तर्हिता इत्येतत् कथितं सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते रक्षणाय च लोकानां देवानामुपकारिणि तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी देवीमाहात्म्ये चतुर्थः On that Saturday.